है। आज रविवार है। रविवार को हम सूर्य देव भगवान की पूजा अर्चना करते हैं। प्रिय भक्तों, जो भी भक्त सच्चे मन से रविवार के दिन सूर्य देव भगवान के इस मंत्र का 108 बार जाप कर लेता है, सूर्य देव भगवान उसकी सभी मनोकामनाएं पूर्ण करते हैं तथा उसके ऊपर अपार धन की वर्षा करते हैं। जो भी भक्त सच्चे मन से सूर्य देव भगवान के इस मंत्र का जाप करता है, सूर्य देव भगवान उसके घर में सुख समृद्धि लाते हैं, धन ऐश्वर्य लाते हैं और कभी भी किसी भी प्रकार की कोई कमी नहीं होने देते। तो चलिए जानते हैं सूर्य देव भगवान का वो शक्तिशाली दिव्य मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दे और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दे। मंत्र। गृहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दहतु मे रवि। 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 गृहाणामादिरादित्यो लोकलक्षणकारकः। रक्षणकारकः। विषमस्थानसम्भूतां पीडां दहतु मे रवि। गृहाणामादिरादित्यो लोकलक्षणकारकः। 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 विषमस्थानसम्भूतां पीडां दहतु मे रवि। गृहाणामादिरादित्यो लोकलक्षणकारकः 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 विषमस्थानसम्भूतां पीडां दहतु मे रवि। गृहाणामादिरादित्यो लोकलक्षणकारकः। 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 विषमस्थानसम्भूतां पीडां दहतु मे रवि।